कारशून्यम् त्रिगुणैर्विहीनम् ओङ्कारविद्यं परमं पवित्रम् आकारशून्यं त्रिगुणैर्विहीनम् ओङ्कारविद्यं परमं पवित्रं प्रापञ्चकारं परिपूर्णरूपं श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं तीलेषु तैलं दधनी बसर्पिर् व्याप्तं च विश्वे परमं निधानं सर्वस्य संस्थं प्रदेशे श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णम् धर्मस्य वृद्धैः सुजनस्य मुक्त्यै दुष्टप्रजाय परिवर्तनाय विश्वेभतिर्णं शमतीतमायं श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं दीप्ताननं तं परिपूर्णबोधं सदा समाधौ परिमाग्नचित्तं कृपाभिपूर्णं प्रतिताप्तोलोकं श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणां प्रपद्ये श्रीरामकृष्णं मरेदं सुवर्णम् प्रतिपाद्यतुल्यं नारीषु मातुः तद्बोधयन्तं चरितायणीनां श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणां प्रपद्ये श्रीरामकृष्णम् गङ्गासुषिक्तं मलिनाम्बुशुद्धं राशेन्द्रशक्ति रय एव रुक्मं पापिष्टमेवं विपुनातियस्तं श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णम् पण्डितपूर्ण कठिनैर्वचोभिर्यद्बोधयन्ति श्रुतिसारभूतं येनैव तत्त्वं सुगमायितं तं श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णम् दुर्गे दुर्गेयरूप शिशुवाद्विभाति सर्वज्ञमूर्तेस्तनधीतशास्त्रः देवाधिदेवोऽपि नरत्वमाप्तं श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणां प्रपद्ये श्रीरामकृष्णम् शरणं प्रपद्य। प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये श्रीरामकृष्णं शरणं प्रपद्ये শ্রী ও কৃষ্ণ ধ্যানম পেজ একশো পঁচর ওন সেভেন্টি ফাই হৃদয়মলমধ্যে রাজিক सदशदखिलभेदातीतमेकस्वरूपम् प्रकृतिविकृतिशून्यम् नित्यमानन्दमूर्तिं प्रकृतिविकृतिशून्यम् नित्यमानन्दमूर्तिम् विमलपरमहंशं रामकृष्णं भजामः विमलपरमहंश रामकृष्णं भजामः निरुपममतिसूक्ष्मं निष्प्रपञ्चं निरीहम् गगनसदृशमीश सर्वभूताधिवाशम् त्रिगुणरहितसचित् ब्रह्मरूपं वरेण्यम् त्रिगुणरहितसचित् ब्रह्मरुपं वरेण्यम् विमलपरमहंशं रामकृष्णं भजामः विमलपरमहंश रामकृष्णं भजामः वितरितुमवतीर्णं ज्ञानभक्तिः प्रशान्ति प्रणयगलितचित्तं जीवदुःखासहिष्णुं धृतसहजसमाधिं चीन् मायं कोमलाङ्गम् धृतसहजसमाधिं चीन् विमलपरमहंसं रामकृष्णं भजामः विमलपरमहंश रामकृष्णं भजामः स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतार वरिष्ठाय राम नमः अवतार वरिष्ठाय रामकृष्णायति नमः आचण्डालप्रतिहतरयो यस्य प्रेम प्रवाह लोकातितोऽप्यहनजहो जहो लोका त्रैलोक्येप्यप्रतिमा महिमा जानकी प्राणवन्धो त्रैलोक्येप्य प्रतिमा महिमा जानकी प्राणबन्धो भक्त्याज्ञानमृतवरवपुः सीतायो यो हीरामन् भक्त्या ज्ञानं मृतवरवपुः शीतययो हिरामन् स्तब्धिकृत्या प्रलयकलितम् बाहुवत्थं महान्तं हे त्वा रात्रिं प्रकृतिसहजा अन्धतमिश्रमिश्रं गीतं शान्तं मधुरमपि यः सिंहनादं जगर्ज गीतं शान्तं मधुरमपि यः सिंहानादं जगर्ज सोऽयं जातः प्रथितपुरुषो रामकृष्णं स्विदानिं सोऽयं जातः रथितपुरुषो रामकृष्णं स्विदानिम्

शक्ति समुद्र समोथ तरङ्गं दर्शितप्रेम विजृं शक्ति समुद्र समोथ तरङ्गं दर्शित प्रेम विजृं संशय राक्षसनाशमहास्त्रं संशय राक्षसनाशमहास्त्रं यामि गुरुं शरणं भव वैद्यं यामि गुरुं शरणं भव वेद्यम् नारदेव जय जय नरदेवारदेवादेव जय जाय देव अद्वयतात्त्वसमाहितचित्तम् प्रोज्वलभक्ति पटावृतव्रेत्वम् अद्वयतत्वसमाहितचित्वं प्रोज्वलभक्ति पटावृतव्रेत्वं कर्मकाले परमाद्भुतचेष्टम् कर्मकाले परमाद्भुतचेष्टं यामि गुरुम् शरणं भव वैद्यं यामि गुरुं शरणं भव वैद्यं देव जय जय नरदेव देव जय जाय नार देवानरदेवादे जय जय नर देवनर देवदेवा जय जय नर देवनर देवदेव जय जय नर देव भगवदीता षोड़ शिक्षी चैप्टर। ओम पार्थाय प्रतिबोधिता भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टाद्वशाध्यायिनीम् अम्ब त्वाम् भगवद्गीते भवद्वेषिणीम् वसुदेवाशुतं देवं कंसचाणोरमर्दनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरुम् अथ षोडशोऽध्यायः दैवासुरसम्पदविभागयोग श्रीभगवानुवाच अभयं सत्वसं शुद्धिर्ज्ञानयोगव्यवस्थितिः दानं दमस्य यज्ञस्य श्रद्धायस्तप आर्जवम् अहिंसासत्तमक्रोध दयाभूतेश्वलो दयाभूतेष्वलोलुप्तं मार्दवं ह्रेरचापलं तेजक्षमाधृते शौचम् अद्रोहनातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो क्रोधपारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीं दैवीसम्पद्विमोक्षाय निबध्याय सुरीमता मासु च सम्पदं दैवीम् अभिजातस्य पाण्डव दौभूत स्वर्गौ लोकेस्मिन् दैव आशूर एव च दैवाविस्तरसप्रोक्त आशुरं पार्थमि शृणु प्रवृत्तिञ्च निवृत्तिञ्च जनान विदुरासुराः नाशौचं नापि चाचारो न ना तेषु विद्यते सत्यम् असत्यमप्रतिष्ठं ते, ते। जगद्वाहुरणीश्वरम् किमन्नत्कामहेतुकम् एतं दृष्टिम् अवष्टभ्य नष्टात्मानल्पबुद्धयः प्रभवन्तग्रकर्माणः जगतो जगतोहिताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहाद्गृहे स्रग्राहन् प्रवर्तन्ते शुचिव्रताः चिन्तामपरिमेयाञ्च प्रलयन्तामुपाश्रिताः कामोपभोगपरमा एताबोधेति निश्चिताः आशापाशशतैर्मर्धाः कामक्रोधपरायणाः इहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्से मनोरथम् इदमस्ति ददपि मे भविष्यति पुनर्धनम् असौ मया हतश्रत्रुर्हन्निष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आड्डोऽभिजनवानस्मि को न षस्ति सदृशो मया जक्षे दास्यामि मोदिश्य इत्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमवृताः प्रशक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धा धनमानमदान्विताः यजन्ते नाम जज्ञैस्ते दम्भेनावेधिपूर्वकम् अहङ्कारं बलं दर्पम् कामं क्रोधं च मामात्मा परदेहेषु प्रद्भिष्यन्तभ्यसूयका तानाहं क्रूरान् संसारेषु न राघवान् क्षिप्र्याम्याजश्रमशोभान् आशुरेवे जोनिषु जो आशुरिमिजोनिमापन्नां मूढा जन्मनि जन्मनि मां प्रापैव कौन्तेय ततो यन्त्याधमां गतिं त्रिवेधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभस्तमादेतत्रयं त्यजेत् एतैर्विमुक्तकौन्तेयस्तमोदारय श्रीभिरिनरः आचारत्यात्मनः श्रेयस्ततो याति परां गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिम् अवाप्नोति न सुखं न परां गतिं शास्त्रं प्रमानं ते कार्यकार्या ज्ञात्वा शास्त्रविधानोक्तं कर्म ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पदविभागयोगनाम षोडशोऽध्यायः वसुदेवासुतं देवं कंसचाणुरमर्दनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरुं मूकं करोति वाचालम् पङ्गुङ्गलङ्घायते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु जय जी के जय जय महामाय की जय जय स्वामीजी महाराज जी की जय जय रघुवीर शीतला गंगा माय के जय দুশো ছিয়াত্তর সঙ্গীত সংগ্রহ টু সেভেন সিক্স মলয় সমীরে ভেসে আসে মলয় সমীরে ভেসে আসে কি মধুর মলয় সমীরে ভেষে আসে কি মধুর গীতি ল চলো দেখে আসি উজ্বলি ছে চলো দেখে আসি উজ্বলিছে দিশি কোটি সিরূপ মাধুরী মলয় ভেসে আসে কি মধুর গীতি তপক্ষী নকায় ক্ষুদিরাম হয় সাধনা করি কঠ নকায় ক্ষুদিরাম সাধনা করি কঠোর কোন দেবতায় আনিলা ধরায় কোন দেবতায় আনিলা ধরা নন্দনবন বিহারি মলয় সমীরে ভেসে আসে মধুর গীতি হাপ ভরা এ ম ধরা সার্থ কলু সম এই মরুভূমি বুঝিয়েল নেমে সিঞ্চিতে প্রেম বারি পাপ তাপ ভরা এমলিন ধরা সার্থ কল সম এই মরুভূমি নেমে সিঞ্চিতে প্রেম বারি ছো আল হৃদয় নি স্বার্থ সার্থ ভুলিয়া ছো আল হৃদয় নি স্বার্থ সার্থ মোহিতে ভুলিয়া আজি প্রেমের দীক্ষা তগের শিখা প্রেমের দীক্ষা ত্যাগের শিখ লহ আপনা পাশরি মলয় সমীরে ভেসে আসে কি মধুর গীতি লহরি চলো দেখে আসি উজ্বলিছে দিশে চলো দেখে আসি উজ্বলিছে দিস শশী রূপ মাধুরী মলয় সমী ভেসে আসে কি মধুর গীতি লহরি কি মধুর গীতি লহরি কি মধুর গীত লহরি ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु